अथातस्नेहविधिमध्यायं व्याख्यास्यामः। इति हस्माहुरात्रेयादयो महर्षयः। गुरुशीतसरस्निग्ध मन्दसूक्ष्ममृदुद्रवम् औषधं स्नेहनं प्रायः विपरीतं विरूक्षणम्। गुरुशीतसरस्निग्धमन्दसूक्ष्ममृदुद्रवम् औषधं स्नेहनं प्रायो विपरीतं विरूक्षणम्। गुरुशीतसरस्निग्धमन्दसूक्ष्ममृदुद्रवम् औषधं स्नेहनं प्रायो विपरीतं विरूक्षणम्। गुरुशीतसरस्निग्धमन्दसूक्ष्ममृदुद्रवम् औषधं स्नेहनं प्रायो विपरीतं विरूक्षणम्। सर्पिर्मज्जावसातैलम् स्नेहेषु प्रवरं मतम्। तत्रापि चोत्तमं सर्पिः संस्कारस्यानुवर्तनात्। सर्पिर्मज्जावसातैलं स्नेहेषु प्रवरं मतम्। तत्रापि चोत्तमं सर्पिः संस्कारस्यानुवर्तनात्। सर्पिर्मज्जावसातैलं स्नेहेषु प्रवरं मतम्। तत्रापि चोत्तमं सर्पिः संस्कारस्यानुवर्तनात्। सर्पिर्मज्जावसातैलं स्नेहेषु प्रवरं मतम्। तत्रापि चोत्तमं सर्पिः संस्कारस्यानुवर्तनात्। माधुर्यादविदाहित्वात् जन्माद्येव च शीलनात्। पित्तघ्नास्ते यथा पूर्वम् इतरघ्ना यथोत्तरम्। माधुर्यादविदाहित्वात् जन्माद्येव च शीलनात्। पित्तघ्नास्ते यथा पूर्वमितरघ्ना यथोत्तरम्। माधुर्यादविदाहित्वात् जन्माद्येव च शीलनात्। पित्तघ्नास्ते यथा पूर्वमितरघ्ना यथोत्तरम्। माधुर्यादविदाहित्वात् जन्माद्येव च शीलनात्। पित्तघ्नास्ते यथा पूर्वमितरघ्ना यथोत्तरम्। घृतात् तैलं गुरुवसा तैलान्मज्जा ततोऽपि च द्वाभ्यां त्रिभिश्चतुर्भिस्तैः यमकस्त्रिवृतो महान्। घृतात् तैलं गुरुवसा तैलान्मज्जा ततोऽपि च द्वाभ्यां त्रिभिश्चतुर्भिस्तैर्यमकस्त्रिवृतो महान्। घृतात् तैलं गुरुवसा तैलान्मज्जा ततोऽपि च द्वाभ्यां त्रिभिश्चतुर्भिस्तैर्यमकस्त्रिवृतो महान्। घृतात् तैलं गुरुवसा तैलान्मज्जा ततोऽपि च द्वाभ्यां त्रिभिश्चतुर्भिस्तैर्यमकस्त्रिवृतो महान्। स्वेद्य संशोध्य मद्यस्त्री व्यायामासक्तचिन्तकाः। वृद्धबालाबलकृशाः रूक्षाः क्षीणाश्ररेतसः। स्वेद्य संशोध्य मद्यस्त्री व्यायामासक्तचिन्तकाः।
स्वेद्य संशोध्य मध्यस्त्री व्यायामासक्तचिन्तकाः वृद्धबाला बलकृशा रूक्षाः क्षीणास्ररेतसः वृद्धबाला बलकृशा रूक्षाः क्षीणास्ररेतसः स्वेद्य संशोध्य मध्यस्त्री व्यायामासक्तचिन्तकाः वृद्धबाला बलकृशा रूक्षाः क्षीणास्ररेतसः स्वेद्य संशोध्य मध्यस्त्री व्यायामासक्तचिन्तकाः वृद्धबाला बलकृशा रूक्षाः क्षीणास्ररेतसः वातार्तस्यन्दतिमिर दारुणप्रतिबोधिनः वातार्तस्यन्दतिमिरदारुणप्रतिबोधिनः स्नेह्यानत्वति मन्दाग्नि तीक्ष्णाग्निस्थूलदुर्बलाः ऊरुस्तम्भाति साराम गलरोगगरोदरैः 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 मूर्च्छाच्छर्ग्यरुचिश्लेष्म तृष्णामद्यैश्च पीडिताः अपप्रसूता युक्ते च नस्ये बस्तौ विरेचने मूर्च्छाच्छर्ग्यरुचिश्लेष्म तृष्णामद्यैश्च पीडिताः अपप्रसूता युक्ते च नस्ये बस्तौ विरेचने मूर्च्छाच्छर्ग्यरुचिश्लेष्म तृष्णामद्यैश्च पीडिताः अपप्रसूता युक्ते च नस्ये बस्तौ विरेचने मूर्च्छाच्छर्ग्यरुचिश्लेष्म तृष्णामद्यैश्च पीडिताः अपप्रसूता युक्ते च नस्ये बस्तौ विरेचने तत्र धीस्मृतिमेधादि काङ्क्षिणां शस्यते घृतम् तत्र धीस्मृतिमेधादि काङ्क्षिणां शस्यते घृतम् ग्रन्थिनाडीक्रमिश्लेष्म मेदो मारुतरोगिषु तैलं लाघवदाढ्यार्थि क्रूरकोष्ठेषु देहिषु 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 वातातपाध्वभारस्त्री व्यायामक्षीणधातुषु रूक्षक्लेशक्षमात्यग्नि वातावृतपथेषु च वातातपाध्वभारस्त्री व्यायामक्षीणधातुषु
वातातपाध्वभारस्त्रीव्यायामक्षीणधातुषु रूक्षक्लेशक्षमात्यग्निवातावृतपथेषु च रूक्षक्लेशक्षमात्यग्निवातावृतपथेषु च वातातपाध्वभारस्त्रीव्यायामक्षीणधातुषु रूक्षक्लेशक्षमात्यग्निवातावृतपथेषु च वातातपाध्वभारस्त्रीव्यायामक्षीणधातुषु रूक्षक्लेशक्षमात्यग्निवातावृतपथेषु च शेषौ वसातु सन्ध्यस्थि शेषौ वसातु सन्ध्यस्थि मर्मकोष्ठरुजासु च मर्मकोष्ठरुजासु च तथा दग्धाहतभ्रष्ट योनिकर्णशिरोरुजि योनिकर्णशिरोरुजि शेषौ वसातु सन्ध्यस्थि मर्मकोष्ठरुजासु च शेषौ वसातु सन्ध्यस्थि मर्मकोष्ठरुजासु च तथा दग्धाहतभ्रष्टयोनिकर्णशिरोरुजि तथा दग्धाहतभ्रष्टयोनिकर्णशिरोरुजि शेषौ वसातु सन्ध्यस्थि मर्मकोष्ठरुजासु च तथा दग्धाहतभ्रष्टयोनिकर्णशिरोरुजि शेषौ वसातु सन्ध्यस्थि मर्मकोष्ठरुजासु च तथा दग्धाहतभ्रष्टयोनिकर्णशिरोरुजि तैलं प्रावृषि वर्षान्ते सर्पिरन्यौ तु माधवे सर्पिरन्यौ तु माधवे ऋतौ साधारणे स्नेहः शस्तोऽह्निविमले रवौ तैलं प्रावृषि वर्षान्ते सर्पिरन्यौ तु माधवे तैलं प्रावृषि वर्षान्ते सर्पिरन्यौ तु माधवे ऋतौ साधारणे स्नेहः शस्तोऽह्निविमले रवौ तैलं प्रावृषि वर्षान्ते सर्पिरन्यौ तु माधवे ऋतौ साधारणे स्नेहः शस्तोऽह्निविमले रवौ तैलं प्रावृषि वर्षान्ते सर्पिरन्यौ तु माधवे ऋतौ साधारणे स्नेहः शस्तोऽह्निविमले रवौ तैलं त्वरायां शीतेऽपि घर्मेऽपि च घृतं निशि निश्येव पित्ते पवने संसर्गे पित्तवत्यपि तैलं त्वरायां शीतेऽपि घर्मेऽपि च घृतं निशि तैलं त्वरायां शीतेऽपि घर्मेऽपि च घृतं निशि निश्येव पित्ते पवने संसर्गे पित्तवत्यपि निश्येव पित्ते पवने संसर्गे पित्तवत्यपि तैलं त्वरायां शीतेऽपि घर्मेऽपि च घृतं निशि निश्येव पित्ते पवने संसर्गे पित्तवत्यपि तैलं त्वरायां शीतेऽपि घर्मेऽपि च घृतं निशि निश्येव पित्ते पवने संसर्गे पित्तवत्यपि निश्यन्यथा वातकफात् रोगास्युः पित्ततो दिवा निश्यन्यथा वातकफाद् रोगास्युः पित्ततो दिवा युक्त्या वचारयेत् स्नेहम् भक्ष्याद्यन्नेन वस्तिभिः न स्याभ्यञ्जनगण्डूष मूर्धकर्णाक्षितर्पणैः युक्त्या वचारयेत् स्नेहम् भक्ष्याद्यन्नेन वस्तिभिः न स्याभ्यञ्जनगण्डूष मूर्धकर्णाक्षितर्पणैः युक्त्या वचारयेत् स्नेहम् भक्ष्याद्यन्नेन वस्तिभिः न स्याभ्यञ्जनगण्डूष मूर्धकर्णाक्षितर्पणैः
युक्त्यावचारयेत् स्नेहं भक्ष्याद्यन्नेन बस्तिभिः न स्याभ्यञ्जनगण्डूषमूर्धकर्णाक्षितर्पणैः रसभेदैककत्वाभ्याम् चतुष्षष्टिर्विचारणाः स्नेहस्यान्याभिभूतत्वात् अल्पत्वाच्च क्रमात् स्मृताः रसभेदैककत्वाभ्याम् चतुष्षष्टिर्विचारणाः स्नेहस्यान्याभिभूतत्वादल्पत्वाच्च क्रमात् स्मृताः रसभेदैककत्वाभ्याम् चतुष्षष्टिर्विचारणाः स्नेहस्यान्याभिभूतत्वादल्पत्वाच्च क्रमात् स्मृताः रसभेदैककत्वाभ्याम् चतुष्षष्टिर्विचारणाः स्नेहस्यान्याभिभूतत्वादल्पत्वाच्च क्रमात् स्मृताः यथोक्तहेत्वभावाच्च नाच्छपेयो विचारणात् स्नेहस्य कल्पः श्रेष्ठः स्नेहकर्माशु साधनात् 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 द्वाभ्याम् चतुर्भिरष्टाभिः यामैर्जीर्यन्ति याः क्रमात् ह्रस्वमध्योत्तमा मात्राः तास्ताभ्यश्च ह्रसीयसीम् द्वाभ्याम् चतुर्भिरष्टाभिर्यामैर्जीर्यन्ति याः क्रमात् ह्रस्वमध्योत्तमा मात्रास्तास्ताभ्यश्च ह्रसीयसीम् द्वाभ्याम् चतुर्भिरष्टाभिर्यामैर्जीर्यन्ति याः क्रमात् ह्रस्वमध्योत्तमा मात्रास्तास्ताभ्यश्च ह्रसीयसीम् द्वाभ्याम् चतुर्भिरष्टाभिर्यामैर्जीर्यन्ति याः क्रमात् ह्रस्वमध्योत्तमा मात्रास्तास्ताभ्यश्च ह्रसीयसीम् कल्पयेद्वीक्ष्य दोषादीन् प्रागेव तु ह्रसीयसीम् ह्यस्तने जीर्ण एवान्ने स्नेहोच्छशुद्धये बहुः कल्पयेद्वीक्ष्य दोषादीन् प्रागेव तु ह्रसीयसीम् ह्यस्तने जीर्ण एवान्ने स्नेहोच्छशुद्धये बहुः कल्पयेद्वीक्ष्य दोषादीन् प्रागेव तु ह्रसीयसीम् ह्यस्तने जीर्ण एवान्ने स्नेहोच्छशुद्धये बहुः कल्पयेद्वीक्ष्य दोषादीन् प्रागेव तु ह्रसीयसीम् ह्यस्तने जीर्ण एवान्ने स्नेहोच्छशुद्धये बहुः शमनः क्षुद्वतो नन्नः मध्यमात्रश्च शस्यते ब्रह्मणो
ब्रह्मणो रसमद्याद्यैः स भक्तोऽल्पहितः स च शमनः क्षुद्वतो नन्नो मध्यमात्रश्च शस्यते ब्रह्मणो रसमद्याद्यैः स भक्तोऽल्पहितः स च शमनः क्षुद्वतो नन्नो मध्यमात्रश्च शस्यते ब्रह्मणो रसमद्याद्यैः स भक्तोऽल्पहितः स च शमनः क्षुद्वतो नन्नो मध्यमात्रश्च शस्यते ब्रह्मणो रसमद्याद्यैः स भक्तोऽल्पहितः स च बालवृद्धपिपासार्त स्नेहद्विन्मद्यशीलिषु स्त्रीस्नेहनित्यमन्दाग्नि सुखितक्लेशभीरुषु बालवृद्धपिपासार्तस्नेहद्विन्मद्यशीलिषु स्त्रीस्नेहनित्यमन्दाग्निसुखितक्लेशभीरुषु बालवृद्धपिपासार्तस्नेहद्विन्मद्यशीलिषु स्त्रीस्नेहनित्यमन्दाग्निसुखितक्लेशभीरुषु मृदुकोष्ठाल्पदोषेषु काले चोष्णे कृशेषु च मृदुकोष्ठाल्पदोषेषु काले चोष्णे कृशेषु च प्राङ्मध्योत्तरभक्तोऽसौ अधो मध्योर्ध्वदेहजान् व्याधीञ्जयेद्बलं कुर्यात् अङ्गानां च यथाक्रमम् प्राङ्मध्योत्तरभक्तोऽसावधो मध्योर्ध्वदेहजान् व्याधीञ्जयेद्बलं कुर्यादङ्गानां च यथाक्रमम् प्राङ्मध्योत्तरभक्तोऽसावधो मध्योर्ध्वदेहजान् व्याधीञ्जयेद्बलं कुर्यादङ्गानां च यथाक्रमम् प्राङ्मध्योत्तरभक्तोऽसावधो मध्योर्ध्वदेहजान् व्याधीञ्जयेद्बलं कुर्यादङ्गानां च यथाक्रमम् वार्युष्णमध्येनु पिबेत् स्नेहे तत्सुखपक्तये आस्योपलेपशुद्ध्यै च तौवरारुष्करेण तु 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 जीर्णाजीर्णविशङ्कायां पुनरुष्णोदकं पिबेत् तेनोद्गारविशुद्धिः स्यात् ततश्च लघुता रुचिः जीर्णाजीर्णविशङ्कायां पुनरुष्णोदकं पिबेत् तेनोद्गारविशुद्धिः स्यात् ततश्च लघुता रुचिः
तेनोद्गारविशुद्धिः स्यात् ततश्च लघुता रुचिः जीर्णाजीर्णविशङ्कायां पुनरुष्णोदकं पिबेत् तेनोद्गारविशुद्धिः स्यात् ततश्च लघुता रुचिः जीर्णाजीर्णविशङ्कायां पुनरुष्णोदकं पिबेत् तेनोद्गारविशुद्धिः स्यात् ततश्च लघुता रुचिः भोज्योन्नं मात्रया पास्यन् श्वः पिबन् पीतवानपि द्रवोष्णमनभिष्यन्ति नातिस्निग्धमसङ्करम् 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 उष्णोदकोपचारी स्यात् ब्रह्मचारी क्षपाशयः न वेगरोधी व्यायाम क्रोधशोकहिमातपान् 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 प्रवातयानयानाध्व भाष्याद्यासनसंस्थितिः नीचाद्युच्चोपधानाः स्वप्नधूमरजांसि च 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 यान्यहानि पिबेत्तानि तावन्त्यन्यान्यपि त्यजेत् सर्वकर्मस्वयं प्रायः व्याधिक्षीणेषु च क्रमः यान्यहानि पिबेत्तानि तावन्त्यन्यान्यपि त्यजेत् सर्वकर्मस्वयं प्रायो व्याधिक्षीणेषु च क्रमः यान्यहानि पिबेत्तानि तावन्त्यन्यान्यपि त्यजेत् सर्वकर्मस्वयं प्रायो व्याधिक्षीणेषु च क्रमः यान्यहानि पिबेत्तानि तावन्त्यन्यान्यपि त्यजेत् सर्वकर्मस्वयं प्रायो व्याधिक्षीणेषु च क्रमः उपचारस्तु शमने कार्यस्नेहे विरिक्तवत्
कार्यस्नेहे विरिक्तवत् त्र्यहमच्छं मृदौ कोष्ठे क्रूरे सप्तदिनं पिबेत् उपचारस्तु शमने कार्यस्नेहे विरिक्तवत् त्र्यहमच्छं मृदौ कोष्ठे क्रूरे सप्तदिनं पिबेत् उपचारस्तु शमने कार्यस्नेहे विरिक्तवत् त्र्यहमच्छं मृदौ कोष्ठे क्रूरे सप्तदिनं पिबेत् उपचारस्तु शमने कार्यस्नेहे विरिक्तवत् त्र्यहमच्छं मृदौ कोष्ठे क्रूरे सप्तदिनं पिबेत् सम्यक् स्निग्धोऽथवा यावत् अतः सात्मी भवेत्परम् वातानुलोम्यं दीप्तोऽग्निः वर्चस्निग्धमसंहतम् सम्यक् स्निग्धोऽथवा यावदतः सात्मी भवेत्परम् वातानुलोम्यं दीप्तोऽग्निर्वर्चस्निग्धमसंहतम् सम्यक् स्निग्धोऽथवा यावदतः सात्मी भवेत्परम् वातानुलोम्यं दीप्तोऽग्निर्वर्चस्निग्धमसंहतम् सम्यक् स्निग्धोऽथवा यावदतः सात्मी भवेत्परम् वातानुलोम्यं दीप्तोऽग्निर्वर्चस्निग्धमसंहतम् स्नेहोद्वेगः क्लमः सम्यक् स्निग्धे रूक्षे विपर्ययः अतिस्निग्धे तु पाण्डुत्वम् घ्राणवक्त्रगुदस्रवाः स्नेहोद्वेगः क्लमः सम्यक् स्निग्धे रूक्षे विपर्ययः अतिस्निग्धे तु पाण्डुत्वं घ्राणवक्त्रगुदस्रवाः स्नेहोद्वेगः क्लमः सम्यक् स्निग्धे रूक्षे विपर्ययः अतिस्निग्धे तु पाण्डुत्वं घ्राणवक्त्रगुदस्रवाः स्नेहोद्वेगः क्लमः सम्यक् स्निग्धे रूक्षे विपर्ययः अतिस्निग्धे तु पाण्डुत्वं घ्राणवक्त्रगुदस्रवाः अमात्रया हितो काले मिथ्याहारविहारतः स्नेहः करोति शोभार्षः तन्द्रास्तम्भविसंज्ञताः अमात्रया हितो काले मिथ्याहारविहारतः स्नेहः करोति शोभार्षस्तन्द्रास्तम्भविसंज्ञताः अमात्रया हितो काले मिथ्याहारविहारतः स्नेहः करोति शोभार्षस्तन्द्रास्तम्भविसंज्ञताः अमात्रया हितो काले मिथ्याहारविहारतः स्नेहः करोति शोभार्षस्तन्द्रास्तम्भविसंज्ञताः कण्डूकुष्ठज्वरोत्क्लेश शूलानाः भ्रमादिकान् कण्डूकुष्ठज्वरोत्क्लेश शूलानाः भ्रमादिकान् शुतृष्णोल्लेखनस्वेद रूक्षपानान्न तक्रारिष्टखलोद्दाल यवश्यामाककोद्रवम् शुतृष्णोल्लेखनस्वेद रूक्षपानान्न भेषजम्
क्षुतृष्णोल्लेखनस्वेदरूक्षपानान्न भेषजम् तक्रारिष्टखलोद्दालयवश्यामाककोद्रवम् तक्रारिष्टखलोद्दालयवश्यामाककोद्रवम् क्षुतृष्णोल्लेखनस्वेदरूक्षपानान्न भेषजम् तक्रारिष्टखलोद्दालयवश्यामाककोद्रवम् क्षुतृष्णोल्लेखनस्वेदरूक्षपानान्न भेषजम् तक्रारिष्टखलोद्दालयवश्यामाककोद्रवम् पिप्पली त्रिफलाक्षौद्र पथ्या गोमूत्रगुग्गुलु यथा स्वं प्रतिरोगं च स्नेहव्यापदि साधनम् पिप्पली त्रिफलाक्षौद्र पथ्या गोमूत्रगुग्गुलु यथा स्वं प्रतिरोगं च स्नेहव्यापदि साधनम् पिप्पली त्रिफलाक्षौद्र पथ्या गोमूत्रगुग्गुलु यथा स्वं प्रतिरोगं च स्नेहव्यापदि साधनम् पिप्पली त्रिफलाक्षौद्र पथ्या गोमूत्रगुग्गुलु यथा स्वं प्रतिरोगं च स्नेहव्यापदि साधनम् विरूक्षणे लङ्घनवत् कृतातिकृतलक्षणम् विरूक्षणे लङ्घनवत् कृतातिकृतलक्षणम् स्निग्धद्रवोष्णधन्वोत्थ रसभुक्स्वेदमाचरेत् स्निग्धस्त्यहं स्थितः कुर्यात् विरेकं वमनं पुनः स्निग्धद्रवोष्णधन्वोत्थ रसभुक्स्वेदमाचरेत् स्निग्धस्त्यहं स्थितः कुर्याद् विरेकं वमनं पुनः स्निग्धद्रवोष्णधन्वोत्थ रसभुक्स्वेदमाचरेत् स्निग्धस्त्यहं स्थितः कुर्याद् विरेकं वमनं पुनः स्निग्धद्रवोष्णधन्वोत्थ रसभुक्स्वेदमाचरेत् स्निग्धस्त्यहं स्थितः कुर्याद् विरेकं वमनं पुनः एकाहं दिनमन्यच्च कफमुत्क्लेश्य तत्करैः मांसलामेदुराभूरि श्लेष्माणो विषमाग्नयः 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 स्नेहोचिताश्च ये स्नेह्याः तान् पूर्वं रूक्षयेत्ततः संस्नेह्य शोधये देवम् स्नेहव्यापन्न जायते स्नेहोचिताश्च ये स्नेह्यास्तान् पूर्वं रूक्षयेत्ततः संस्नेह्य शोधये देवं स्नेहव्यापन्न जायते स्नेहोचिताश्च ये स्नेह्यास्तान् पूर्वं रूक्षयेत्ततः
संस्नेह्य शोधये देवं स्नेहव्यापन्न जायते। स्नेहोचिताश्च ये स्नेह्यास्तान् पूर्वं रूक्षयेत्ततः संस्नेह्य शोधये देवं स्नेहव्यापन्न जायते। अलं मलानीरयितुम् स्नेहश्चासात्म्यतां गतः बालवृद्धादिषु स्नेह परिहारासहिष्णुषु अलं मलानीरयितुं स्नेहश्चासात्म्यतां गतः बालवृद्धादिषु स्नेह परिहारासहिष्णुषु अलं मलानीरयितुं स्नेहश्चासात्म्यतां गतः बालवृद्धादिषु स्नेह परिहारासहिष्णुषु अलं मलानीरयितुं स्नेहश्चासात्म्यतां गतः बालवृद्धादिषु स्नेह परिहारासहिष्णुषु योगानिमाननुद्वेगान् सद्यस्नेहान् प्रयोजयेत् प्राज्यमां सरसास्तेषु पेया वा स्नेहभर्जिता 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 तिलचूर्णश्च सस्नेह हाणितः कृशरा तथा क्षीरपेयाघृताढ्योष्णा दध्नो वासगुडस्सरः तिलचूर्णश्च सस्नेह फाणितः कृशरा तथा क्षीरपेयाघृताढ्योष्णा दध्नो वासगुडस्सरः तिलचूर्णश्च सस्नेह फाणितः कृशरा तथा क्षीरपेयाघृताढ्योष्णा दध्नो वासगुडस्सरः तिलचूर्णश्च सस्नेह फाणितः कृशरा तथा क्षीरपेयाघृताढ्योष्णा दध्नो वासगुडस्सरः पेया च पञ्चप्रसृता स्नेहैस्तण्डुलपञ्चमैः सप्तैते स्नेहनाः सद्यः स्नेहाश्च लवणोल्बणाः पेया च पञ्चप्रसृता स्नेहैस्तण्डुलपञ्चमैः सप्तैते स्नेहनाः सद्यः स्नेहाश्च लवणोल्बणाः पेया च पञ्चप्रसृता स्नेहैस्तण्डुलपञ्चमैः सप्तैते स्नेहनाः सद्यः स्नेहाश्च लवणोल्बणाः पेया च पञ्चप्रसृता स्नेहैस्तण्डुलपञ्चमैः सप्तैते स्नेहनाः सद्यः स्नेहाश्च लवणोल्बणाः तद्ध्यभिष्यन्यरूक्षं च सूक्ष्ममुष्णं व्यवायि च गुडानूपामिषक्षीर
तिलमाशसुरादधि तिलमाशसुरादधि तद्ध्यभिष्यन्यरूक्षं च सूक्ष्ममुष्णं व्यवायि च तद्ध्यभिष्यन्यरूक्षं च सूक्ष्ममुष्णं व्यवायि च गुडानूपामिषक्षीरतिलमाशसुरादधि गुडानूपामिषक्षीरतिलमाशसुरादधि तद्ध्यभिष्यन्यरूक्षं च सूक्ष्ममुष्णं व्यवायि च गुडानूपामिषक्षीरतिलमाशसुरादधि तद्ध्यभिष्यन्यरूक्षं च सूक्ष्ममुष्णं व्यवायि च गुडानूपामिषीरतिलमाशसुरादधि कुष्ठशोभप्रमेहेषु स्नेहार्थं न प्रकल्पयेत् स्नेहार्थं न प्रकल्पयेत् त्रिफलापिप्पलीपथ्या गुग्गुल्वादिविपाचितान् कुष्ठशोभप्रमेहेषु स्नेहार्थं न प्रकल्पयेत् कुष्ठशोभप्रमेहेषु स्नेहार्थं न प्रकल्पयेत् त्रिफलापिप्पलीपथ्या गुग्गुल्वादिविपाचितान् त्रिफलापिप्पलीपथ्या गुग्गुल्वादिविपाचितान् कुष्ठशोभप्रमेहेषु स्नेहार्थं न प्रकल्पयेत् त्रिफलापिप्पलीपथ्या गुग्गुल्वादिविपाचितान् कुष्ठशोभप्रमेहेषु स्नेहार्थं न प्रकल्पयेत् त्रिफलापिप्पलीपथ्या गुग्गुल्वादिविपाचितान् स्नेहान्यथा स्वमेतेषां योजयेदविकारिणः क्षीणानां त्वामयैरग्नि देहसन्धुक्षणक्षमान् स्नेहान्यथा स्वमेतेषां योजयेदविकारिणः क्षीणानां त्वामयैरग्निदेहसन्धुक्षणक्षमान् स्नेहान्यथा स्वमेतेषां योजयेदविकारिणः क्षीणानां त्वामयैरग्निदेहसन्धुक्षणक्षमान् स्नेहान्यथा स्वमेतेषां योजयेदविकारिणः क्षीणानां त्वामयैरग्निदेहसन्धुक्षणक्षमान् दीप्तान्तराग्निः परिशुद्धकोष्ठः प्रत्यग्रधातुर्बलवर्णयुक्तः दृढेन्द्रियो मन्दजरश्शतायुः स्नेहोपसेवी पुरुषः प्रदिष्टः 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 इति श्रीवैद्यपतिसिंहगुप्तसूनुः श्रीमद्वाग्भटविरचितायाम् अष्टाङ्गहृदयसंहितायां सूत्रस्थाने स्नेहविधिर्नाम षोडशोऽध्यायः।